एष रेडियो नेपालः सम्प्रति समाचाराः श्रूयन्ताम् प्रवाचकः उपेन्द्र दाहालः। अद्य देशस्य विशेषतः तराई भागेषु अन्येषु क्षेत्रेषु च विशेष नियमेन निष्ठया च छठ पर्व समायोज्यते। कार्तिक शुक्ल चतुर्थ्यां स्नात्वा शुद्धाचरणे स्थित्वा च अद्य षष्ठ्यां तिथौ सूर्याय अर्घ्य प्रदान पुरस्सरं षष्ठी पर्वणः आयोजनं विधीयते। षष्ठ्यां तिथौ विधीयमानत्वात् षष्ठी षष्ठी इति कृत्वा अपभ्रंशतः नेपाल्यां छठ इत्यस्य पर्वणः नाम सञ्जातमिति अनुमीयते। समाजे पर्वेदं छठी मैया पूजा नाम्ना च प्रसिद्धमस्ति। अस्य पर्वणः अवसरे जनकपुर वीरगंज सहितानां बारा पर्सा रौतहट प्रवृत्ति जनपदानां नदी ह्रद पुष्करिणी प्रवृत्ति जलाशयाः नववधूरीव विभूषिताः सन्ति। पौराणिक ग्रन्थस्य महाभारतस्य अनुसारेण द्रौपद्या सहितानां पञ्चानां पाण्डवानां अज्ञातवासस्य अवधौ तस्य गुप्तवासस्य सफलतायै सूर्यदेवः आराधितः आसीत्। तस्मिन् समये पाण्डवाः विराटराजस्य आसादे गुप्तवासे आसन्निति उल्लिखितम् वर्तते। लोककथनस्य अनुसारेण तस्मादेव समयात् छठ पर्वणः समायोजनस्य परम्परा प्रारब्धा वर्तते। छठ पर्वणः उपासकाः पूर्वेद्युः पञ्चम्यां तिथौ आदिवसं निराहारं स्थित्वा खरना इति शर्करायाः पायसं खादन्ति। व्रतालवः भगवतः सूर्यस्य प्रसादत्वेन ठकुआ भुसुआ वा प्रवृत्तिनि मिष्टान्नानि निर्मान्ति। सायं नद्यादि जलाशयेषु स्नात्वा अस्तमितं सूर्यम् अर्घ्यप्रदानेन पूजयन्ति। आरात्रं भजन कीर्तनादिभिः भगवन्तं सूर्यं स्तुवन्ति च। अद्य षष्ठ्यां तिथौ उपस्य स्वसप्तम्यां तिथौ उदीयमानाय सूर्याय पुनः अर्घ्य प्रदान पुरस्सरं पर्वेदं सम्पन्नतां याति। अस्मिन् पर्वणि उपस्य सूर्य पूजनेन सन्तान प्राप्ति सुख समृद्धि लाभः चर्मरोगनाशश्च भवन्तीति धार्मिक विश्वासः समाजे चिराय प्रतिष्ठितो वर्तते। छठ पर्वणः उपलक्ष्ये शुभकामना सन्देशं ददत् राष्ट्रपतिः रामचन्द्र पौडेलः पर्वेदं नेपाली समाजे विद्यमानाः वर्गीय जातीय लैंगिक प्रवृत्तिः सर्वविध विभेद कुरीति विसंगतिः समाप्य सकलान् नेपालिनः राष्ट्रियैकताम् अभिवर्धयितुं मौलिक संस्कृतिं संरक्षितुं संवर्धयितुं च पारस्परिक सद्भावम् अतिरिक्तं सुदृढीकर्तुं च प्रेरयतीति विश्वासं व्यनक्ति। उपराष्ट्रपतिना रामसहाय प्रसाद यादवेन प्रदत्ते शुभकामना सन्देशे छठ पर्वणा सामूहिकतायाः एकतायाश्च भावम् अभिवाद्य व्यक्तेः मनोवचन कर्मसु पवित्रता शुद्धता च सञ्चरतः इत्युल्लिखितं वर्तते। उपलक्ष्येऽस्मिन् शुभकामना सन्देशं ददत् प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः छठ पर्वणा राष्ट्रिय एकतां सुदृढीकर्तुं पारस्परिक विश्वास सम्बन्धौ अतिरिक्तं प्रगाढीकर्तुं च साहाय्यं मिलतीति विश्वासं व्यनक्ति। सन्देशे प्रधानमन्त्रिणा प्रचण्डेन भूगोल क्षेत्र फलयोग दृष्ट्या नेपालः अल्पसन्नपि भाषा कला संस्कृति पर्वोत्सव वेशभूषा सभ्यतानां दृष्ट्या विश्वं विशालः वैभवशाली च अस्तीति उल्लिखितं वर्तते। सभामुखेन देवराज घिमिरे भिदेन सूर्यदेवं षष्ठीमातरं च प्रपूज्य समाराध्य च समायोज्यमानस्य नेपालिनां महता छठ पर्वणः अवसरे स्वदेशे विदेशेषु च विद्यमानेषु समेषु नेपालीषु शुभकामना व्यक्ता वर्तते। एतदवसरे शुभकामना सन्देशं ददति पूर्व राष्ट्रपतिः विद्यादेवी भण्डारी छठ पर्व प्रवृत्तीनां पर्वणां माध्यमेन वैविध्ययुक्ते नेपाली समाजे सामाजिक सद्भावस्य एकतायाश्च प्रवर्धनाय साहाय्यं मिलतीति उल्लिख्य अनेन पर्वणा राष्ट्रियैकता अतिरिक्तं सुदृढा भविष्यतीति विश्वासं व्यनक्ति। मिथिलाञ्चले प्रेम समर्पणयोः प्रतीकरूपं सामा चखेवा पर्व अद्य ह्यः प्रारब्धं वर्तते। कार्तिक शुक्ल पञ्चम्यां छठ पर्वणः खरना दिवसेवा प्रारब्धं पर्वेदं 10 दिनानि समायोज्यते। एकादशे दिवसे पूर्णिमायां सामा चखेवा विसर्जनेन समाप्यते। 10 दिनानि विशेषतो मिथिला क्षेत्रस्य भगिन्याः स्वेषां भातॄणां दीर्घायुष्यं प्रकाम्य सामा चखेवा क्रीडनं कुर्वन्ति। सामा चखेवा क्रीडनेन भातॄणाम् आयुष्यं प्रवर्धते भगिनीः प्रति सम्बन्धः प्रगाढश्च भवतीति जनविश्वासो वर्तते।
प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्ड भाषते जलवायु परिवर्तन सम्बद्धस्य संयुक्त राष्ट्र संघीय संरचना महासन्देहे पक्ष राष्ट्राणां कोप 28 नामधेये 28 सम्मेलने जलवायु परिवर्तनेन नेपाले श्रेष्ठस्य प्रभावस्य विषये स्पष्टतया विषयोपस्थापनं विधास्यते। नेपाल पर्वतारोहण संघेन सोलुखुम्बु जनपदस्य सगरमाथा शिविरे काला पत्थर स्थाने ह्य आयोजितं शान्ति दीप हस्तान्तरण ध्वजोत्तोलन कार्यक्रमं सम्बोधयन् प्रधानमन्त्री प्रचण्डः अभाषत सम्मेलने जलवायोः परिवर्तनस्य प्रभावस्य न्यूनीकरणाय सहयोगस्य अपेक्षयापि अधिकारस्य विषय प्राथमिकतया प्रस्तोष्यते। अस्यैव मार्गशीर्ष मासस्य 14 दिवसतः 26 दिवसं यावत् संयुक्त अरब इमिरेट्स देशस्य दुवै स्थाने कोप 28 सम्मेलनम् आयोक्ष्यमाणं वर्तते। सोलुखुम्बु जनपदस्य खुम्बु पासाङलामु ग्रामपालिकया प्रधानमन्त्रिणे पुष्पकमल दाहाल प्रचण्डाय विभिन्नाभिः त्रिसूत्रीय याचनाभिः सहितं ज्ञापनपत्रम् अर्पितमस्ति। ह्य ग्रामपालिकाममुं प्राप्ताय प्रधानमन्त्रिणे प्रचण्डाय अध्यक्ष मिङमा छिरी शेर्पा स्थानीय समस्यानां समाधानाय ध्यानाकर्षणं कारयन् ज्ञापनपत्रमिदम् अर्पयत्। सगरमाथा क्षेत्र योजकस्य मार्गस्य स्तरोन्नतेः योजनां राष्ट्रिय गौरवस्य आयोजना समावेश्य वित्तं विनियोक्तुं ग्रामपालिकया प्रधानमन्त्री अनुरुद्धो वर्तते। एवमेव विद्युतः राष्ट्रिय प्रसारण प्रणालीं संयोज्य जनजीवनम् अतिरिक्तं सहजं विधातुं प्रयासाय प्रधानमन्त्रिणः समक्षम् अनुरुध्य ग्रामपालिकया समस्यानां स्थिर समाधानस्य अपेक्षाभितास्तीति अध्यक्ष शेर्पा अज्ञापयत्। ग्रामपालिकया अर्पितं ज्ञापनपत्रं गृह्णन् प्रधानमन्त्री प्रचण्ड याचनानां सम्बोधनाय अधिकतमः प्रयासः विधास्यते इति विश्वासम् अदापयत्। नेपाल कम्युनिस्ट पार्टी एकीकृत समाजवादी दलस्य अध्यक्ष माधव कुमार नेपालः गदति देशे अस्थिरता सर्जिकायाः शक्ते सक्रियताया हेतो इमां प्रतिबदितुं परिवर्तनकारिण्या शक्त्या तत्परया भाव्यम्। दलस्य केन्द्रीय लेखा परीक्षणायोगेन दलस्य केन्द्रीय कार्यालये ह्य आयोजितं लेखा सञ्चालन व्यवस्थापन सम्बद्ध प्रशिक्षणम् उद्घाटयन् अध्यक्षो नेपालः स्वनेतृत्वस्य दलं संघीय लोकतान्त्रिक गणतन्त्रस्य नेपालस्य वर्तमान संविधानस्य विभिन्न जनान्दोलनेभ्यः प्राप्तानां सम्पूर्णानाम् उपलब्धीनां च रक्षायै यत्किमपि मूल्यम् अर्पयितुं तत्परम् अस्तीति अब्रवीत्। अध्यक्षो नेपालः अकथयत् व्यवस्थायै समाभूय सर्जनात्मको विषयः स्वीकार्यो न भवति। परराष्ट्रमन्त्री एनपी साउद हमास विद्रोही समूहस्य नियन्त्रणे विद्यमानं कञ्चनपुरस्य भीमदत्त नगरपालिकायाः विपिन जोशिनम् उन्मोचयितुं सर्वकारः गभीरेण प्रवर्तितोऽस्तीति भासते। ह्यः कञ्चनपुर जनपदस्य शुक्लाफाँटा नगरपालिकायाः नवनिर्मितस्य कार्यालय भवनस्य उद्घाटन समारोहे मन्त्री साउद इजरायल सर्वकारस्य अनुसारेण जोशी बन्दनावस्थायां जीवितोऽस्ति अमुन्मोचयितुम् अमेरिका देशीय विदेश मन्त्रितः कतार देशस्य विदेश मन्त्रिणोऽपि अनुरुद्धाः सन्तीति अज्ञापयत्। सैव कूटनीतिकरूपेण प्रयासम् अग्रे वर्धाप्य अन्तर्राष्ट्रिय रेडक्रॉस संस्था चापि अनुरुद्धेति असौ अबोधयत्। अत्रान्तरे 43 दिनेभ्यः हमास नाम्नो विद्रोही समूहस्य नियन्त्रणे स्थितस्य कञ्चनपुरस्य विपिन जोशिनः पितृभ्यां पुत्रस्य उन्मोचनाय प्रयासं विधातुं परराष्ट्रमन्त्री एनपी साउद अनुरुद्धो वर्तते। मन्त्री साउद ह्यः महेन्द्रनगरे विपिन जोशिनः पितृभ्यां महानन्द जोशिना पद्मा जोशिना च एवं अनुरुद्धो वर्तते इति समाचाराः।